रेण्यम भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं गायत्रे इदं नमः मम ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा गायत्रे इदं नमः मम ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा गायत्रे इदं नमः मम ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा गायत्रे इदं नमः मम ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा गायत्रे इदं नमः मम ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं गायत्रे इदं नमः मम ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं गायत्रे इदं भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा इदं गायत्रे इदं नमः ॐ सजल सदाय विद्महे ॐ प्रखर प्रज्ञा विद्महे महाकालाय धीमहि तन्नः श्री रामः प्रचोदयात् स्वाहा महाकालाय इदं नमः ॐ सजल सदाय विद्महे महाशक्ते धीमहि भगवती प्रचोदयात् स्वाहा महाशक्ते इदं नमः ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् स्वाहा सूर्याय इदं नमः ॐ भास्कराय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात् स्वाहा सूर्याय इदं